सूर्योपनिषत्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुभागं शस्तनूभिः ऋषेव देवहितं यदायुः स्वस्तिनीन्द्रो वृद्धस्रवाः स्वस्तिनः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ अथ सूर्याधर्वाङ्गिरसं याहाख्यास्यामः ब्रह्म ऋषिः गायत्री छन्दः आदित्यो देवता हंसः सोः हमग्निनारायणयुक्तं बीजम् उल्लेखाशक्ति वेदादिसर्गसंयुक्तं कीलकं चतुर्विधपुरुषार्थं सिद्ध्यर्थे विनियोगः षट्स्वरारूढेन बीजेन षडङ्गं रक्ताम्बुज संस्थितं सप्तास्वरजं हिरण्यवर्णं चतुर्भुजं पद्मद्वयाभयहरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं या एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। सूर्य आत्मा जगतः सस्युषश्च सूर्याद्वैकल्विमानि भूतानि जायन्ते सूर्याज्ञः पर्जन्यो अन्नमात्मा। नमस्ते आदित्य त्वमेव प्रत्यक्षं कर्मकर्तासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं विष्णुरसि त्वमेव प्रत्यक्षं रुद्रोऽसि त्वमेव प्रत्यक्षं मृगसि त्वमेव प्रत्यक्षं यजुरसि त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षं अथर्वासि त्वमेव सर्वं छन्दोसि। आदित्याद्वायुर्जायते आदित्याद् भूमिर्जायते आदित्यादापो जायन्ते आदित्याद् ज्योतिर्जायते आदित्याद् व्योमदिशो जायन्ते आदित्याद्देवा जायन्ते आदित्याद्वेदा जायन्ते आदित्यो वा एतन्मण्डलतपति आसावादित्यो ब्रह्म आदित्यो अन्तःकरण मनोबुद्धिश्चित्तहङ्कारः आदित्यो वै व्यानः समानदानोपानः प्राणः आदित्यो वै श्रोत्रचक्षुरसक्राणघ्राण आदित्यो वै वाक्पाणिपादपायूपस्थः आदित्यो वै शब्दस्पर्शरूपस्पर्शगन्ध आदित्यो वचनादानगमनविसर्गानन्द आनन्दमयो विज्ञानमयो विज्ञानघन आदित्यः। नमो मित्राय भानवे मृत्योर्मापाहि राजिष्टवे विश्वहेतवे नमः। सूर्यां भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव चक्षुर्नो देवः सविता चक्षुर्नौ च पर्वतः चक्षुर्धाता धरातु नः। आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नः सूर्यः प्रचोदयात्। सविता पुरस्तात् सविता पश्चात्तात् सवितोत्तरात् सविता धरातात् सविता नः। सुवतु सर्वतातिगुं सविता नोः राजतां दीर्घमायुः। ओमित्येकाक्षरं ब्रह्म गृणरिति अक्षरे सूर्य इत्यक्षरद्वयम् आदित्य इति त्रीण्यक्षराणि एतस्थैव सूर्य साक्षाक्षरो मनुः। यः सदा हरहर्जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधि भयात् अलक्ष्मीर्न्यस्यति अभक्षभक्षणात् पूतो भवति अगम्यगमनात् पूतो भवति अतितसम्भाषणात् पूतो भवति असत्सम्भाषणात् पूतो भवति। मध्याह्ने सूर्याभिमुखः पठेत् सद्योत्पन्नपञ्चमहापादकात् प्रमुच्यते। सैषा सावित्रीं विद्यां न किञ्चिदपि न कश्चिच्छित्रः संशयेत्य एतां महाभागः प्रातः पठति स भाग्यवान् जायन्ते पशून् विन्दति वेदार्थं लभते त्रिकालजप्त्वा क्रतुशतफलमवाप्नोति। हस्तादादित्ये जपति स महामृत्युं धरति स महामृत्युं धरति स एवं वेद इत्युपनिषत्। ॐ शान्ति शान्ति शान्तिः।